दशमस्कन्धः अथ षष्टितमोऽध्यायः 66th chapter from sloka 11. पौण्ड्रकोऽपि तदुद्योगम् उपलभ्य महारथः अक्षौहिणीभ्यां संयुक्तो निश्चक्राम पुरा द्रुतम् तस्य काशीपतिर्मित्रम् पार्ष्णिग्राहोऽन्वयान् नृप अक्षौहिणीभिः तिस्रिभिः अपश्यत् पौण्ड्रकम् हरिः संकार्यसि गदाशार्ङ्ग श्रीवत्साद्युपलक्षितम् बिभ्राणम् कौस्तुभमणिम् वनमाला विभूषितम् कौशेयवाससीपीते वसानम् गरुडध्वजम् अमूल्यमौल्याभरणम् स्फुरन् मकरकुण्डलम् दृष्ट्वा तमात्मनः तुल्यवेषम् कृत्रिममास्थितम् यथा नटम् रङ्गगतम् विजहासभृशम् हरिः स्थूलैर्गदाभिः परिगैः शक्तिष्टिप्रस्प्रासतो मरैः असिभिः पट्टिशैर्बाणैः प्राहरन्नरयो हरिम् कृष्णस्तु तत्पौण्ड्रककाशिराजयोः बलम् गजस्यन्दनवाजिपत्तिमत् गदासि चक्रेषु विरार्दयद्वृषम्
यथा युगान्ते हुतभुक् पृथक् प्रजाः आयोधनं तत् रथवाजि कुञ्जरद्विपत्खरोष्ट्रैरनिवावखण्डितैः बभौचितं मोदवहं मनस्विनामा क्रीडनं भूतपतेरिवोल्बणम् अथाह पौण्ड्रकं शौरिः भो भो पौण्ड्रक यद्भवान् भूतवाक्येन मामागतान्यस्त्राण्युत्सृजामि ते याजयिष्येऽभिधानं मे यत्त्वज्ञाज्ञवृषादृतम् व्रजामि शरणं तेऽद्य यदि न इच्छामि संयुगम् इति क्षिप्त्वा शितैर्बाणैः विरतीकृत्य पौण्ड्रकम् शिरोवृश्चत् रथाङ्गेन वज्रेण इन्द्रो यथा गिरेः तथा काशीपते काया चिर उत्कृत्य पत्रिभिः न्यपातयत् काशीपुर्या पद्मकोशमिवानिलः एवं मत्सरिणं हत्वा पौण्ड्रकं ससखं हरिः द्वारकामाविशत् सिद्धैः गीयमानकथामृतः एवं मत्सरिणं वक्ता पौण्ड्रकं ससखं हरिः
स नित्यम् भगवद्ध्यानप्रध्वस्ताखिलबन्धनः बिभ्राणश्च हरे राजन् स्वरूपम् तन्मयोऽभवत् शिरः पतितमालोक्य राजद्वारे सकुण्डलम् इमिदम् कस्य वा वक्त्रम् इति संशिशिरे जनाः काशीपतिर्ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराश्च हता राजन्नाथनाथेति प्रारुदन् दक्षिणः तस्य सुतः कृत्वा संस्थाविधिम् पितुः निहत्य पितृहन्तारम् यास्यामि अपचितिम् पितुः इत्यामनाभिसन्धाय स उपाध्यायो महेश्वरम् सुदक्षिणः अर्चयामास परमेन समाधिना प्रीतो विमुक्ते भगवान् तस्मै वरमदाद्भवः पितृहन्त्रिवधोपायम् स वव्रे वरमीप्सितम् दक्षिणाग्निम् परिचर ब्राह्मणैः समरित्विजम् अभिचार विधानेन स चाग्निः प्रमथैर्वृतः
साधयिष्यति सङ्कल्प अब्रह्मण्ये प्रयोजितः इत्यादिष्टस्तथा चक्रे कृष्णायाभिचरन् रति ततोऽग्निरुत्थितः कुण्डान्मूर्तिमानति भीषणः सप्तताम्रशिखाश्मश्रुः अङ्गारोद्गारिलोचनः दंष्ट्रोग्रभ्रुकुटीदण्डकत्प्रेरास्य स्वजिह्वया दंष्ट्रोग्रभ्रुकुटीदण्डकठोरास्य स्वजिह्वया आलिहन् स्विक्किनीनग्नो विदुन्वन्त्रिशिखं ज्वलन् अभ्यां तालप्रमाणाभ्यां कम्पयन्नवनीतलम् सोऽभ्यधावद्धृतो भूतैः द्वारकां प्रदहन् दिशः तम्माभिशारदहनम् आयान्तं द्वारकौकसः विलोक्य तत्र सुस्तर्वे वनदाहे मृगा यथा श्रीहरये नमः।